भवन्तः कृतवन्तः, भवत्यः कृतवत्यः। अस्तु, सर्वेभ्यः धन्यवादाः। तो अस्मिन्नेव क्रमे वयम् अग्रे चलामः। अधुना सः अवसरः आगतः यस्य प्रतीक्षां वयं कुर्वन्तः स्मः। अस्मिन् कार्यक्रमे महता सौभाग्येन समायाता संस्कृतस्य परम विद्वांसः श्रीमन्तः गिरीश तिवारी वर्याः अस्मन् मध्ये विराजमानाः सन्ति। एते महोदयाः सम्प्रति राजकीय उच्चतर माध्यमिक विद्यालयः कोटी अगुंडा टिहरी गढ़वाल मध्ये संस्कृत शिक्षक रूपेण अलंकृताः सन्ति। अतः अहं प्रार्थयामि यत् अस्माकं मार्गं प्रशस्तीकर्तुम् उद्बोधनं कुर्वन्तु इति। उत्तर प्रदेश संस्कृत संस्थानस्य निदेशकवर्यः अत्र एतस्य कार्यक्रमस्य संयोजनं ये कुर्वन्ति तत्र स्तुति भगिनी राजन् महोदयः एवञ्च अत्र समुपस्थिताः सर्वेपि संस्कृताराधकाः ये संस्कृतं पठन्तः सन्ति देशविदेशेभ्यः अपि ये युक्ताः सन्ति तान् सर्वान् अपि अहं प्रणमामि। भवन्तः संस्कृतं पठन्तः सन्ति तद् महतः प्रसन्नतायाः विषयः। वस्तुतः संस्कृतं किमर्थं पठनीयम् इति बहुधा बहुभिः एषः प्रश्नः क्रियते। यदि वयं भारतस्य विषये चिन्तनं कुर्मः अधुना वयं भारते एकं शब्दं बहुधा शृणुमः सनातनधर्मः इति सनातनसंस्कृतिः इति। तर्हि यदा सनातन इति शब्दं वयं शृणुमः धर्मः इति शब्दं यदा शृणुमः तदा चिन्तनं भवति संस्कृतं विना सनातनधर्मस्य सनातनशब्दस्य वा चिन्तनमपि कर्तुं न शक्यते। यः एव किञ्चित् विषयान्तरं करोमि। लोकसभायां यदा अस्माकं सभापतिमहोदयः लोकसभायां याः 22 भाषाः सन्ति तासां भाषाणां विषये सः उक्तवान् यत् तासां भाषाणां सर्वासामपि तत्र अनुवादः भविष्यति। तदेकं यन्त्रं भवति, भवान् यया भाषया वदतु अन्ये स्वभाषया शृण्वन्ति। तदा कश्चन एकः कम्युनिस्ट् जनः तस्य विरोधं कृतवान्। किमर्थं संस्कृतभाषा इति? भवन्तः आयकरजनाः यच्छन्ति, अस्माकम् आयकरस्य किमर्थं भवन्तः दुरुपयोगं कुर्वन्ति इति सः उक्तवान्। तदा सभापतिमहोदयः तम् उक्तवान्, भो महोदयः भवान् कस्मिन् देशे निवसति? संस्कृतं तु भारतस्य आधारभूता भाषा, माता अस्ति एषा भाषा सर्वासामपि भाषाणां। तदा सः तूष्णीम् अभवत्। इत्युक्ते संस्कृतं विना अस्माकं देशस्य कल्पनां कर्तुं न शक्नुमः। पुनश्च एकः शब्दः इतोपि श्रूयते, संस्कृतं संस्कृतिः। संस्कृतिः भवतः अस्माकं संस्कृतं विना संस्कृतिः नास्ति। वयं स्वगृहेषु एव पश्यामः। सामान्यतया अत्र बहुविधजनाः स्युः अहं न जानामि, किन्तु यदि हिन्दूनां विषये यदि वयं वदामः चिन्तयामः तर्हि प्रत्येकमपि हिन्दुः यः अस्ति तस्य गृहे आजन्मनः मृत्युपर्यन्तं सर्वेपि संस्काराः संस्कृतेनैव भवन्ति। भवतु नाम यः यजमानः अस्ति सः संस्कृतस्य सकारमपि न जानाति, किन्तु तस्यापि आस्था तस्य गृहे यः पण्डितः आगच्छति तस्मिन् भवति। सः चिन्तयति एषः किमपि उत्तममेव मम गृहे कुर्वन् अस्ति। तर्हि संस्कृतम् अस्माभिः सह आबाल्यात् एव प्रचलति। अतः प्रत्येकमपि भारतीयेन संस्कृतं तु निश्चयेन अध्येतव्यम्। लोकः इदानीं जगति 7 अर्बुदजनाः ततोपि अधिकजनाः निवसन्ति। विभिन्नधर्मावलम्बिनः देशे विदेशेषु सन्ति। कस्यापि प्रमाणं यथा अस्माकं संस्कृते प्रमाणम् अस्ति कस्यापि नास्ति। यत् पौराणिक अत्यधिकं प्राचीनं कः इति यदा भवति तदा तु अस्माकं भारतीय संस्कृतिः अस्माकं सनातनधर्मः एव अत्यधिकं पौराणिकं। विश्वस्य सर्वप्रथमः ग्रन्थः यः अस्ति सः ऋग्वेदः। सः अपि
संस्कृते एव अस्ति, न को अन्य न कश्चनपि ग्रन्थः तथा लोके नास्ति। पुनश्च बहूनां देशानां ये ग्रन्थाः सन्ति ते ग्रन्थाः केवलं कदाचित् स्वविषये वदन्ति, किन्तु अस्माकं संस्कृतग्रन्थाः तु लोकाय एव समर्पिताः। सर्वेषां मङ्गलकामनाम् इच्छन्ति अस्माकं ग्रन्थाः। अस्माकं 4 वेदाः सन्ति, उपनिषदः सन्ति, अस्माकं पुराणानि उपपुराणानि दर्शनशास्त्राणि यानि कानि अपि सन्ति तानि सर्वाण्यपि लोकाय एव अर्पितानि। जगतः कल्याणाय एव तत्र सूत्राणि सन्ति, जगतः कल्याणाय एव तत्र मन्त्राः सन्ति, किन्तु ते मन्त्राः सन्ति, ते मन्त्राः किं वदन्ति इति आवश्यकता अस्ति, तत्र किं निहितम् अस्ति। इदानीं मम परिचय, अहं संस्कृतभारत्याः मन्ये तत्र परिचयः न जातः स्यात् वा, अस्माकमपि सम्भाषणम् इति अस्माकं पाठनं भवति। सम्भाषणं तु वयं वदामः अस्माकं प्रथमं सोपानं। वस्तुतः तु अस्माकं लक्ष्यमस्ति शास्त्रपर्यन्तं। सम्भाषणम् इत्युक्ते तत्र प्रथमं न, अन्तिमं न, प्रथमम् एतत् सम्भाषणं। वयं भवन्तः अपि ये पठन्तः सन्ति, एतद् अस्माकं प्राथमिकं चरणम्। अस्माभिः प्राप्तव्यं तु अस्ति शास्त्रं। तत्र शास्त्रे यत् निहितमस्ति, बहुवारं वयं वदामः संस्कृते विज्ञानमस्ति, ज्ञानमस्ति, बहु किमपि अस्ति, भाषणेषु वयं वदामः, किन्तु तत्र अस्ति तर्हि तत् प्रदर्शनं करणीयमस्ति। इदानीं जगत् किं पश्यति, भवान् किं प्रस्तुतं कृतवान्, भवतः अन्वेषणं किं, भवान् लोकाय किं दत्तवान्, तद् अस्माकं शास्त्रेषु यद् निहितमस्ति, यद् विज्ञानमस्ति तद् बहिरानेतुमेव अस्माभिः प्रयासः करणीयः। तत्र कथं भविष्यति, तर्हि प्रथमं सोपानं सम्भाषणम् इत्युक्ते जनेषु अस्माभिः एतस्य बीजस्य वपनं करणीयं, यद् वयम् अग्रे गत्वा गत्वा सोपानम् आरुह्य तं वटवृक्षं वयं प्राप्नुमः, यत्र अस्माकं जगतः कल्याणाय सर्वविधं कल्पितमस्ति, तत् अस्माभिः बहिरानेतुं प्रयासः करणीयः। शास्त्रेषु बहु किमपि अस्ति। इदानीं लक्षशः कोटिशः ताडग्रन्थाः सन्ति, किन्तु ते ताडग्रन्थाः पोटलिकासु बद्धाः, तत्र तत्र कपाटिकासु निधानिकासु स्थापिताः सन्ति। तत्र किं ज्ञानमस्ति, तत्तु विशिष्टा काचित् भाषा तत्र भवति। सा भाषा कथम् अवगन्तव्या, तदर्थम् अस्माभिः अभ्यासः करणीयः। बहु किमपि विज्ञानं तत्र अस्ति, किन्तु पाठितारः ये पाठकाः सन्ति, तादृशाः पाठकाः, तादृशाः विद्वांसः अस्माभिः निर्मातव्याः सन्ति। तर्हि ते कथं भविष्यन्ति, अनेन क्रमेण यथा भवन्तः पठन्तः सन्ति, अनेन एव क्रमेण शनैः शनैः भवन्तः अपि तत् तेन मार्गेण तत् प्राप्तुं शक्नुवन्ति। भवतां ये अपत्यानि सन्ति, ये पुत्राः सन्ति, तान् यदि वयं भवन्तः प्रेरयन्ति, वयं प्रेरयामः संस्कृतं पठनाय, तर्हि निश्चयेन अस्माकं भारतस्य परं वैभवं वयं प्राप्तुं शक्नुमः। संस्कृतं विना यथा मुक्तवान् कल्पनां कर्तुमपि न शक्नुमः वयम् अस्माकं देशस्य। अस्माकं परिचयस्य प्रथमम् एतदेव सोपानं संस्कृतमेव। आरम्भकाले, इदानीम् आधुनिकयुगे बहु किमपि पश्यामः, किन्तु प्राचीनकालादेव गुरुकुलानि आसन्, विद्यासंस्थानानि यानि आसन्, तत्र अस्माकं पठनस्य पाठनस्य सर्वविधं माध्यमं सर्वमपि संस्कृतम् आसीत्। बहवः चिन्तयन्ति संस्कृतं नाम ब्राह्मणानां भाषा, संस्कृतं नाम पौरोहित्यस्य भाषा, संस्कृतं नाम कर्मकाण्डस्य भाषा। संस्कृतमेकं माध्यमं, किन्तु तत्र निहितं ज्ञानं तु विपुलम् अस्ति। तत्र लिखितं साहित्यं तु अपारम् अस्ति। तत् सर्वं प्राप्तुम् अस्माभिः सर्वैषु प्रेरणा दातव्या। तत् कथं वयं प्राप्तुं शक्नुमः? अस्माकं ग्रन्थेषु यत् विज्ञानमस्ति, इदानीं वयं पश्यामः, एकः एव जनः, भवन्तः जानन्ति इत्युक्ते संस्कृतपाठकाः किं कर्तुं शक्नुवन्ति। इदानीम् अहं बहुधा उदाहरणं वदामि। यथा भवन्तः जानन्ति पतञ्जलि योगपीठम् अस्ति, तत्रत्य यः मुख्य अस्ति बाबा स्वामी रामदेवः, सः संस्कृतछात्रः, गुरुकुलछात्रः। आचार्य बालकृष्ण संस्कृतछात्रः। भवतु नाम ते उद्योगं वाणिज्यम् इदानीं तेषां यदस्ति, किन्तु एकः संस्कृतछात्रः कियत् कर्तुं शक्नुवन्ति संस्कृतबलेन। सः संस्कृते यत् अस्ति, यत् आयुर्वेदं संस्कृते आसीत्,
आयुर्वेदम् अध्ययनम् अस्ति, बहुकालात् अस्ति, प्राचीनकालादेव आरोग्य यदा अस्माकं ऋषयः तद् दत्तवन्तः तदारभ्य अस्ति। किन्तु तत् बहवः पूर्वमपि कृतवन्तः, एवं नास्ति यत् बाबा रामदेवः प्रथमवारं कृतवान्, किन्तु सः तावता प्रमाणेन कृतवान्, तत् संस्कृतस्य बहिरानयनं, तस्य ज्ञानस्य बहिरानयनं तावता प्रमाणेन कृतवान् यदिदानीं सम्पूर्णमपि जगत् आश्चर्यचकितम् अस्ति। सः पुनः प्रामाणिकतया तस्य अनुसन्धानं कृत्वा एकैकमपि तत्र यत्र तस्य प्रकाशनं भवति पत्रिकासु, विदेशेषु या पत्रिका भवति तदा एव आङ्ग्लेयाः मन्यन्ते ओ एतत् सम्यक् अस्ति। तर्हि एकः संस्कृतछात्रः अस्माकं योगस्य आयुर्वेदस्य कियत् प्रचारं कृतवान्। तदेव मन्त्राः पुस्तके आसन्, किन्तु तादृशाः पाठकाः नासन्। इदानीम् अस्माभिः तत् सर्वं प्राप्तव्यमस्ति। इदानीं विपुलानि अस्माकं साहित्यानि सन्ति, अस्माकं ग्रन्थाः सन्ति, किन्तु संस्कृतस्य अभ्यासः भवति तर्हि तस्य जीवने महान् प्रभावः भवति। इदानीं तु एतदपि प्रामाणिकमस्ति यत् संस्कृतं ये पठन्ति बालाः तेषां बुद्धिलब्धिः अधिका भवति, तेषां बुद्धिस्तरः उत्तमः भवति। बहुत्र एषः अस्माकं प्रयोगः। संस्कृतभारत्यां बहूनि अपत्यानि बहवः बालकाः सन्ति तादृशाः ये इदानीं संस्कृतम् आबाल्यात् तेषां भाषा मातृभाषा संस्कृतमस्ति, ते इदानीं तेषां बुद्धिस्तरः उत्तमः अस्ति, ते इदानीं संस्कारिताः सन्ति, अन्यान् अपि ते बोधयन्ति, अन्यान् अपि ते पाठयन्ति। अतः अस्माभिः निश्चयेन संस्कृतं स्वयं पठनीयम्, अन्येपि प्रेरणीयाः सन्ति। यदि जीवने अवसरः मिलति तर्हि संस्कृतभाषायाः अस्माभिः तस्याः भाषायाः कृते अन्ये कथं पठेयुः, मयापि संस्कृताय किञ्चित् कार्यं करणीयम् इति धिया अपि अस्माभिः चिन्तनीयमस्ति। यदा केवलम् अहं पठितवान् तावदेव न पर्याप्तं, मया पठितम् एतद् ज्ञानम् अन्येपि जानीयुः, संस्कृतविषये अन्येपि परिचयं प्राप्नुयुः, सर्वे अपि अस्माकं बान्धवाः, जातिं विना वयं सर्वान् अपि संस्कृतं पाठयामः, तदा ते अस्माकं अस्माभिः सह एव आगत्य ते अपि सुखम् अनुभवन्ति। अस्माकं देशेषु इदानीं यथा अहं वदामि संस्कृतभारतीद्वारा इदानीं यथा आरम्भकाले भवन्तः जानन्ति, बहवः श्रुतवन्तः स्युः, यदा एतत् संस्कृतभारत्या आरम्भः जातः आसीत् तदा केचन द्वित्राः छात्राः चिन्तितवन्तः वयं संस्कृतस्य एकां पत्रिकां मुद्रापयामः। तदा ते एकं ज्येष्ठं पृष्टवन्तः, महोदय वयं पत्रिकां प्रकाशयितुम् इच्छामः, संस्कृतपत्रिकां। तदा सः महोदय उक्तवान्, अस्तु भवन्तः पत्रिकां प्रकाशयन्तु, किन्तु पत्रिकाः तु अन्याः अपि सन्ति समाजे, भवन्तः अपि एकां पत्रिकाम् आनयिष्यन्ति, जनाः संस्कृतपत्रिका अस्ति धनं दत्त्वा स्वीकरिष्यन्ति, पुनः पूजागृहे कुत्रापि स्थापयन्ति। तो जनाः पठितुं न जानन्ति पत्रिकां, ग्रन्थाः सन्ति, पुस्तकानि सन्ति, किन्तु पाठकाः, तदा सः उक्तवान् पाठकाः कुत्र सन्ति, भवन्तः पाठकानां निर्माणं कुर्वन्तु, यदि पाठकाः भविष्यन्ति तदा पत्रिकां कुर्वन्तु। तर्हि ते उक्तवन्तः किं कुर्मः, कथं? तर्हि सः उक्तवान् भवन्तः तथा एकं पाठ्यक्रमं निर्माणं कुर्वन्तु यत् 10 दिवसेषु सामान्य अपि भारतीयः, सामान्य अपि जनः, निरक्षरः अपि जनः संस्कृतम् अवगन्तुं शक्नुयात्, संस्कृतं वक्तुं शक्नुयात्, तादृशं भवन्तः किमपि निर्माणं कुर्वन्तु। तदा ते युवकाः मिलित्वा संस्कृतसम्भाषणस्य एकं पाठ्यक्रमं निर्मितवन्तः, तदा ते आरम्भं कृतवन्तः। तदा शनैः ते यदा पाठनं कृतवन्तः 1983 मध्ये आरम्भः जातः, इदानीं समग्रे अपि विश्वे बहुषु देशेषु 20 देशेषु इदानीं सम्भाषणकक्षाः पाठ्यक्रमः तत्सर्वं चलति। तर्हि पाठकाः आवश्यकाः। तदा पत्रिका अपि जाता, बहुविधकार्याणि इदानीं जायमानानि भवन्ति, अतः पाठकाः आवश्यकाः। संस्कृतस्य क्षेत्रे किमस्ति, पाठकानाम् अभावः जातः। तत्र बहुविधकारणानि भवन्तः जानन्ति एव, बहूनि आक्रमणानि जातानि, आङ्ग्लेयाः आगताः, अस्माकं संस्कृतिं नाशयितुं ते दृष्टवन्तः, ते चिन्तितवन्तः कथं भारतस्य संस्कृतिः नाशनीया। भारतं तु संस्कृतिप्रधानदेशः, वसुधैव कुटुम्बकम् इति सर्वे जानन्ति,
अस्माकं परिवारः मिलित्वा परिवारः वसन्ति स्म, तर्हि कथं नाशनीयाः? तर्हि ते मूलं दृष्टवन्तः, ओ संस्कृतम् एतस्य मूले अस्ति, यदि संस्कृतं नाशयामः तर्हि भारतस्य संस्कृतिः अपि नष्टा भवति। तदेव मैकाले कृतवान्। सः अस्माकं संस्कृतिं नाशयितुं संस्कृतं नाशितवान्। अस्माकं गुरुकुलानि ते नाशितवन्तः, अस्माकं पाठ्यपद्धतिं ते सर्वं परिवर्तितवन्तः। अतः कालान्तरे संस्कृतं किञ्चित् पृष्ठतः गतम्। किन्तु एतावन्ति वर्षाणि जातानि अपि इदानीं संस्कृतं जीवति इत्युक्ते तत्र अस्माकं बहूनां प्रयासः, अस्माकं विदुषाम्, अस्माकं ज्येष्ठानाम्, अस्माकं विदुषां बहूनां प्रयासाः सन्ति। तेन कारणेन अद्य पर्यन्तमपि अस्माकं संस्कृतं जीवति। तत्र कारण किन्तु अतः अस्माभिः संस्कृतं जीवति इत्युक्ते अस्माकं मुखे यदा संस्कृतं भवति, अहं भवन्तः सर्वानपि निवेदयामि, यदि भवन्तः संस्कृतसम्भाषणं जानन्ति तर्हि समाजं गत्वा श्रावयन्तु, संस्कृतेन वदन्तु भवन्तः, तदा एव भवन्तः समाजं ज्ञापयितुं शक्नुवन्ति यत् संस्कृतम् अपि भाषा अस्ति। नो बहवः जनाः न जानन्ति संस्कृतेन वक्तुं शक्यते, संस्कृतमाध्यमेन पाठयितुं शक्यते इति जनाः न जानन्ति बहवः। भवन्तः हिब्रू भाषायाः विषये जानन्ति, इस्रेल् देशस्य हिब्रू भाषा, सा भाषा मृतभाषा जाता आसीत्, किन्तु तत्रत्य एकः एव जनः आसीत् एलिजेरः, सः तां भाषां पुनरपि प्रतिष्ठापितवान्। या भाषा मृतप्राया जाता आसीत्, तत्र तं देशं परितः मुस्लिम राष्ट्राणि सन्ति, किन्तु सः जनः तां भाषां पुनरपि प्रतिष्ठापितवान्। यद् एकवारम् अहं तत्र सः कुत्रापि आपणं गतवान्, सः एलिजेरः, सः हिब्रू भाषया वदन् आसीत्। तदा कश्चन तं पृष्टवान्, भो महोदय, हिब्रू भाषा तु मृतभाषा, भवान् किमर्थं हिब्रूं वदति? कः वदति इदानीं हिब्रूं? एषा तु मृतभाषा। तदा तस्य वचनमासीत्, महोदय, यावत् पर्यन्तम् एलिजेरः जीवति तावत् पर्यन्तं हिब्रू भाषा मृतभाषा न, यावत् अहं जीवामि तावत् पर्यन्तं, यावत् पर्यन्तम् अहं वदामि तावत् पर्यन्तं हिब्रू भाषा मृतभाषा इति भवता वक्तुम् अधिकारः नास्ति। सः एकः एव आसीत् तदा। तस्य पत्नी यदा पुत्रं प्रसूतवती चिकित्सालये, तदा सः सर्वान् चिकित्सकान् उक्तवान् आसीत् यत् मम पत्नी यदा पुत्रं वा पुत्रीं वा प्रसूतं करोति, केनापि तस्य करणे किमपि न वक्तव्यं, मौनं भवन्तु। प्रसवानन्तरं सर्वप्रथमम् अहं मम पुत्रस्य पुत्र्या वा करणे हिब्रूं श्रावयामि। तस्य निर्बन्धः आसीत् तत्र चिकित्सकानां कृते। तदा चिकित्सकाः न उक्तवन्तः किमपि। यदा तस्य पत्नी अपत्यं प्रसूतवती, तदा सः तम् आहूतवन्तः एलिजेरं, सः आगत्य स्वपुत्रस्य अपत्यस्य करणे हिब्रूं श्रावितवान्। तादृशं तस्य दृढभावः आसीत्, स्वस्य तादृशं आत्मगौरवम् आसीत् स्वभाषां प्रति। तर्हि तथैव अस्माभिः अपि एतस्याः भाषायाः कृते अस्माकमपि गौरवं भवेत्। न केवलं गौरवं भवेत्, आत्मनि मम मनसि गौरवम् अस्ति, किन्तु अहं तत् कृते किं कुर्वन् अस्मि? संस्कृतस्य वर्धनाय, पोषणाय तस्य कृते मया किं कर्तव्यं, किं वा अहं कुर्वन् अस्मि? सर्वैः अपि अस्माभिः संस्कृतज्ञैः एषा भाषा पठनीया, पाठनीया च। अग्रे अग्रे यदा एषा भाषा वर्धते तदा एव वयं लक्ष्यं प्राप्तुं शक्नुमः। अतः प्रत्येकमपि भारतीयेन एषा भाषा निश्चयेन अध्येतव्या, स्वपुत्रान् अपि वयं निश्चयेन पाठयामः। यदि एकतः अन्यं यदा एषा भाषा गच्छति तदा एव अस्माकं राष्ट्रं, यथा वयं विश्वगुरुः इति वदामः, तदा एव। संस्कृतं विना विश्वगुरुः इति कल्पनां कर्तुं न शक्नुमः। विश्वगुरुः इत्युक्ते वयं भौतिकसाधनैः विश्वगुरुः इति भवितुं न इच्छामः। भारतस्य तु आत्मवत्परदारेषु परद्रव्येषु लोष्टवत्, पुनः वयं सर्वानपि भ्रातरं वयं मन्यामहे। अतः अस्माभिः एषा भाषा अस्माकं सहायिका अस्ति। विश्वगुरु इत्युक्ते विश्वबन्धुत्वस्य भावना, आत्मवत् भावना सर्वेषु। कुत्रापि अस्माकं मनसि अन्यान् प्रति द्वेषभावना न भवेत्। वयं जेतुमिच्छामः जगत्, किन्तु अस्माकं संस्कृत्यनुगुणं वसुधैव कुटुम्बकम् इति भावनया वयं जेतुमिच्छामः। तथैव भारतस्य विवेकानन्दः अपि यदा तत्र शिकागो देशं गतवान् आसीत्, सः अनया भाषया एव विश्वं जितवान् आसीत्। तस्य ज्ञानं भवतु नाम सः आङ्ग्लभाषया उक्तवान् स्यात्, किन्तु तस्य मूले तस्य ज्ञानं तु संस्कृते एव।
अस्माकं वेदस्य अस्माकं उपनिषदः एतेषां ग्रन्थानाम् अध्ययनं कृत्वा एव तत्र गतवान् अस्ति। इदानीं पर्यन्तमपि अस्माकं देशे यः कोऽपि तादृशः महान् विद्वान् अभवत् सः संस्कृतं पठित्वा एव तस्य ख्याति जाता अस्ति। बहूनां मूले अद्य अस्माकं यः पूर्वं राष्ट्रपति APJ अब्दुल कलाम जी आसीत्, सः श्रीमद्भगवद्गीतायाः सर्वदा अपि तस्य महिमामण्डनं करोति स्म। सः यद्यपि मुस्लिम, किन्तु सः भगवद्गीतायाः महत्त्वं जानाति स्म, तस्य तत्त्वानां विषये जानाति स्म, भारतीयसंस्कृतेः विषये सः जानाति स्म, संस्कृतस्य विषये तस्य शक्तेः विषये सः जानाति स्म। अतः अस्माभिरपि एषा भाषा पठनीया पाठनीया च। निरन्तरं यदि वयं पठामः पाठयामः अग्रे नयामः, स्वपुत्रान् स्वपत्नीः भवतु नाम गृहे ये केऽपि सन्ति सर्वान् अपि पाठयित्वा वयम् अस्माकं देशम् अग्रे नयामः। विश्वबन्धुत्वस्य शान्तेः कृते एषा भाषा नितराम् आवश्यकी अस्ति। एतावत् उक्त्वा भवन्तः सर्वेपि उत्तमं पठन्तु, संस्कृतस्य अभ्यासं कुर्वन्तु, अन्यान् अपि पाठयन्तु इति निवेदनं कृत्वा मम वाणीं विरमामि। वदतु संस्कृतं, जयतु भारतं। धन्यवादाः।